मित्राणि, नमो नमः। अष्टमीकक्षायाः रुचिरा इति पाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं नवमपाठस्य चतुर्थं भागं पठामः। पाठस्य नाम अस्ति सप्तभगिन्यः इति। पाठस्य तृतीये भागे अस्माभिः पठितं यत् अध्यापिका छात्रयोः मध्ये सप्तकेन्द्रशासितराज्यानां विषये चर्चा भवति। अध्यापिका सप्तराज्यानां संस्कृतिः महत्त्वपूर्णा अस्ति इति बोधयति। तदा राजीवः एकं प्रश्नं पृच्छति। राजीवः किं पृच्छति इति अस्मिन् भागे पठामः। राजीवः वदति, भवती गृहे यथा सर्वाधिका रम्या मनोरमा च भगिनी भवति, तथैव भारतगृहेऽपि सर्वाधिकाः रम्या इमाः सप्तभगिन्यः सन्ति। आदौ शब्दार्थान् पश्यामः। भवति इत्यत्र भवती इति ईकारान्तस्त्रीलिङ्गशब्दः, सम्बोधने प्रथमा विभक्तिः, एकवचनं च अस्ति, अर्थात् अध्यापिके। गृहे इत्यत्र गृह इति अकारान्तनपुंसकलिङ्गशब्दः, सप्तमी विभक्तिः, एकवचनम् अस्ति, गेहे इत्यर्थः। यथा इति अव्ययपदम् अस्ति, येन प्रकारेण इत्यर्थः। सर्वाधिका इत्यत्र सर्वाधिका इति आकारान्तस्त्रीलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति, अर्थात् अधिकतमा इति भावार्थः। रम्या इत्यत्र रम्या इति आकारान्तस्त्रीलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति, अर्थात् रमणीया इत्यर्थः। मनोरमा इत्यत्र मनोरमा इति आकारान्तस्त्रीलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति, अर्थात् मनोहारिणी इत्यर्थः। भगिनी अर्थात् स्वसा इत्यर्थः। भवति इत्यत्र भूधातुः लट् लकारः, प्रथमपुरुषः, एकवचनं च अस्ति, अर्थात् वर्तते। तथैव इति अव्ययपदम् अस्ति, तेन प्रकारेण इत्यर्थः। भारतगृहे इत्यत्र भारतगृह इति अकारान्तनपुंसकलिङ्गशब्दः, सप्तमी विभक्तिः, एकवचनम् अस्ति, अर्थात् भारतदेशे इत्यर्थः। इमाः इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः, स्त्रीलिङ्गं, द्वितीया विभक्तिः, बहुवचनम् अस्ति, एताः इत्यर्थः। सप्तभगिन्यः अर्थात् सप्तराज्यानि इति भावार्थः। अधुना अस्य वाक्यस्य भावम् अवगच्छामः। भवति अर्थात् वर्तते इति। भगिनी कीदृशी भवति? भगिनी सर्वाधिका रम्या मनोरमा च भवति। भगिनी कुत्र सर्वाधिका रम्या मनोरमा च भवति? गृहे भगिनी सर्वाधिका रम्या मनोरमा च भवति। गृहे यथा भगिनी सर्वाधिका रम्या मनोरमा च भवति, तथैव काः सन्ति? गृहे यथा भगिनी सर्वाधिका रम्या मनोरमा च भवति, तथैव इमाः सप्तभगिन्यः सन्ति। इमाः सप्तभगिन्यः अर्थात् सप्तराज्यानि
कुत्र भगिनी इव सन्ति? इमाः सप्त भगिन्यः भारतगृहे भगिनी इव सन्ति। भारतगृहे इमाः सप्त भगिन्यः भगिनी इव कीदृश्यः सन्ति? गृहे यथा सर्वाधिका रम्या मनोरमा च भगिनी भवति, तथैव सर्वाधिका रम्याः इमाः सप्त भगिन्यः सन्ति। अध्यापिका वदति, मनस्यागता ते इयं भावना परमकल्याणमयी, परं सर्वे न तथा अवगच्छन्ति। अधुना शब्दार्थान् पश्यामः। मनस्यागता इत्यत्र मनसि आगता इति विच्छेदः, अर्थात् हृदये उत्पन्ना। मनसि इत्यत्र मनस् इति सकारान्तनपुंसकलिङ्गशब्दः, सप्तमी विभक्तिः, एकवचनम् अस्ति। आगता इत्यत्र आ उपसर्गः, गम् इति धातुः, त प्रत्ययः च भवति। ते इत्यत्र युष्मद् इति दकारान्तसर्वनामशब्दः, षष्ठी विभक्तेः एकवचनस्य वैकल्पिकं रूपम् अस्ति। तव इत्यर्थः। इयम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः, स्त्रीलिङ्गं, प्रथमा विभक्तिः, एकवचनं च अस्ति। एषा इत्यर्थः। भावना इत्यत्र भावना इति आकारान्तस्त्रीलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति। विचारः इति भावार्थः। परमकल्याणमयी इत्यत्र परमकल्याणमयी इति ईकारान्तस्त्रीलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति। अर्थात् हितकारिणी। परम् इति अव्ययपदम् अस्ति, किन्तु इत्यर्थः। सर्वे इत्यत्र सर्व इति अकारान्तसर्वनामशब्दः, पुल्लिङ्गं, प्रथमा विभक्तिः, बहुवचनम् अस्ति। सर्वे जनाः इत्यर्थः। न इति निषेधार्थबोधकम् अव्ययपदम्। नहि इत्यर्थः। तथा इति अव्ययपदम् अस्ति, अर्थात् तादृशम्। अवगच्छन्ति इत्यत्र अव उपसर्गः, गम् धातुः, लट् लकारः, प्रथमपुरुषः, बहुवचनम् अस्ति। अर्थात् जानन्ति अथवा चिन्तयन्ति। अधुना प्रश्नोत्तराणां माध्यमेन वाक्यस्य भावम् अवगच्छामः। न अवगच्छन्ति अर्थात् न जानन्ति इति। के न अवगच्छन्ति? सर्वे न अवगच्छन्ति। सर्वे कां न अवगच्छन्ति? सर्वे भावनां न अवगच्छन्ति। सर्वे कीदृशीं भावनां न अवगच्छन्ति? परमकल्याणमयीं भावनां सर्वे न अवगच्छन्ति। कुत्र आगतां परमकल्याणमयीं भावनां सर्वे न अवगच्छन्ति। मनसि आगतां परमकल्याणमयीं भावनां सर्वे न अवगच्छन्ति। कस्य मनसि आगतां परमकल्याणमयीं भावनां सर्वे न अवगच्छन्ति? ते मनसि आगतां परमकल्याणमयीं भावनां सर्वे न अवगच्छन्ति। अस्मिन् वाक्ये ते इति पदं कस्मै प्रयुक्तम्? अस्मिन् वाक्ये ते इति पदं राजीवाय प्रयुक्तम्। अध्यापिका पुनः कथयति यत् अस्तु, अस्ति तावदेतेषां विषये किञ्चित् वैशिष्ट्यमपि कथनीयम्। सावहितमनसा शृणुत। साम्प्रतं शब्दार्थान् पश्यामः। अस्तु इत्यत्र अस् धातुः, लोट् लकारः,
प्रथमपुरुषः एकवचनं च अस्ति। भवतु इत्यर्थः, ठीक है इति हिन्द्यर्थः। एतेषाम् अर्थात् राज्यानां। विषये इत्यत्र विषय इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं च अस्ति। अर्थात् सम्बन्धे इत्यर्थः। किञ्चिद् इति अव्ययपदम् अस्ति। किमपि इत्यर्थः। वैशिष्ट्यम् इत्यत्र वैशिष्ट्य इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। विशिष्टता इत्यर्थः। कथनीयम् इत्यत्र कथ धातुः अनीयर् प्रत्ययः कथनीय इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। वक्तव्यम् इत्यर्थः। सावहितमनसा इत्यत्र सावहितमनस् इति सकारान्तनपुंसकलिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। सावधानमनसा इत्यर्थः। शृणुत इत्यत्र श्रु धातुः परस्मैपदं लोट् लकारः मध्यमपुरुषः बहुवचनम् अस्ति। श्रवणं कुरुत इत्यर्थः। अधुना वाक्यस्य भावं जानीमः। अस्ति अर्थात् वर्तते इति। किम् अस्ति? कथनीयम् अस्ति। किं कथनीयम् अस्ति? वैशिष्ट्यं कथनीयम् अस्ति। कियत् वैशिष्ट्यम् अपि कथनीयम् अस्ति। किञ्चिद् वैशिष्ट्यम् अपि कथनीयम् अस्ति। केषां विषये किञ्चिद् वैशिष्ट्यम् अपि कथनीयम् अस्ति। एतेषां सप्तराज्यानां विषये किञ्चिद् वैशिष्ट्यम् अपि कथनीयम् अस्ति। वाक्ये एतेषाम् इति पदं केषां कृते प्रयुक्तम्? वाक्ये एतेषाम् इति पदं सप्तराज्यानां कृते प्रयुक्तम्। एतेषां राज्यानां विषये किञ्चिद् वैशिष्ट्यम् अपि कथनीयम्। अतः किं करणीयम्? एतेषां राज्यानां विषये किञ्चिद् वैशिष्ट्यम् अपि कथनीयम्। अतः सावहितमनसा श्रोतव्यम्। अध्यापिका पुनः वदति। जनजातिबहुलप्रदेशोऽयं। गारो, खासी, नगा, मिजो प्रभृतयः बहवः जनजातीयाः अत्र निवसन्ति। अधुना शब्दार्थान् पश्यामः। जनजातिबहुलप्रदेशः इत्यत्र जनजातिबहुलप्रदेश इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। अर्थात् विविधजनजातीनां राज्यम् इत्यर्थः। अयम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः पुल्लिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति। एषः इत्यर्थः। गारो, खासी, नगा, मिजो प्रभृतयः इत्यत्र गारो, खासी, नगा, मिजो प्रभृति इति इकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनं च अस्ति। गारो, खासी, नगा, मिजो प्रकारकाः विभिन्नाः जनजातीयाः इत्यर्थः। बहवः इत्यत्र बहु इति उकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। भूयांसः इत्यर्थः। जनजातीयाः इत्यत्र जनजातीय इति उकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः
बहुवचनम् अस्ति, अर्थात् स्थानीयजनाः। अत्र इति स्थानबोधकम् अव्ययपदम्। सप्तराज्येषु इति भावः। निवसन्ति इत्यत्र नि उपसर्गः, वस् धातुः, लट् लकारः प्रथमपुरुषः बहुवचनम् अस्ति। वासं कुर्वन्ति इत्यर्थः। इदानीं भावम् अवगच्छामः। निवसन्ति, वासं कुर्वन्ति इति। वाक्ये अत्र इति अव्ययपदस्य कः अभिप्रायः? वाक्ये अत्र इति अव्ययपदं सप्तराज्येषु इति अर्थं बोधयति। के सप्तराज्येषु निवसन्ति? जनजातीयाः सप्तराज्येषु निवसन्ति। कियन्तः जनजातीयाः सप्तराज्येषु निवसन्ति? बहवः जनजातीयाः सप्तराज्येषु निवसन्ति। के जनजातीयाः सप्तराज्येषु निवसन्ति? गारो, खासी, नगा, मिजो प्रभृतयः बहवः जनजातीयाः सप्तराज्येषु निवसन्ति। कीदृशे प्रदेशे गारो, खासी, नगा, मिजो प्रभृतयः बहवः जनजातीयाः निवसन्ति? जनजातिबहुलप्रदेशे गारो, खासी, नगा, मिजो प्रभृतयः बहवः जनजातीयाः निवसन्ति। अग्रिमं वाक्यं पश्यन्तु। शरीरेण ऊर्जस्विनः एतत् प्रादेशिकाः बहुभाषाभिः समन्विताः पर्वपरम्पराभिः परिपूरिताः स्वलीलाकलाभिश्च निष्णाताः सन्ति। इदानीं शब्दार्थान् पश्यन्तु। शरीरेण इत्यत्र शरीर इति अकारान्तनपुंसकलिङ्गशब्दः। तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् देहेन इत्यर्थः। ऊर्जस्विनः इत्यत्र ऊर्जस्विन् इति नकारान्तपुल्लिङ्गशब्दः। प्रथमा विभक्तिः बहुवचनम् अस्ति। ऊर्जायुक्ताः इत्यर्थः। एतत् प्रादेशिकाः इत्यत्र एतत् प्रादेशिक इति अकारान्तपुल्लिङ्गशब्दः। प्रथमा विभक्तिः बहुवचनम् अस्ति। प्रदेशवासिनः इत्यर्थः। बहुभाषिभिः इत्यत्र बहुभाषा इति आकारान्तस्त्रीलिङ्गशब्दः। तृतीया विभक्तिः बहुवचनम् अस्ति। अनेकभाषाद्वारा अन्वित इति अकारान्तपुल्लिङ्गशब्दः। प्रथमा विभक्तिः बहुवचनम् अस्ति। युक्ताः इत्यर्थः। पर्वपरम्पराभिः इत्यत्र पर्वपरम्परा इति आकारान्तस्त्रीलिङ्गशब्दः। तृतीया विभक्तिः बहुवचनं च अस्ति। उत्सवैः संस्कारैः च इत्यर्थः। परिपूरिताः इत्यत्र परिपूरित इति अकारान्तपुल्लिङ्गशब्दः। प्रथमा विभक्तिः बहुवचनम् अस्ति। परिपूर्णाः अथवा समृद्धाः इत्यर्थः। स्वलीलाकलाभिः इत्यत्र स्वलीलाकला इति आकारान्तस्त्रीलिङ्गशब्दः। तृतीया विभक्तिः बहुवचनम् अस्ति, अर्थात् स्वस्य कौशलकलादिभिः इत्यर्थः। निष्णाताः इत्यत्र निष्णात इति अकारान्तपुल्लिङ्गशब्दः। प्रथमा विभक्तिः बहुवचनम् अस्ति। कुशलाः अथवा निपुणाः इत्यर्थः। सन्ति इत्यत्र अस् धातुः लट् लकारः प्रथमपुरुषः बहुवचनम् अस्ति। वर्तन्ते इत्यर्थः।
अधुना भावार्थं पश्यामः। सन्ति अर्थात् वर्तन्ते इति। के सन्ति? एतत् प्रादेशिकाः जनाः सन्ति। एतत् प्रादेशिकाः जनाः कीदृशाः सन्ति? एतत् प्रादेशिकाः जनाः निष्णाताः सन्ति। एतत् प्रादेशिकाः जनाः काभिः निष्णाताः सन्ति? एतत् प्रादेशिकाः जनाः स्वलीलाकलाभिः निष्णाताः सन्ति। एतत् प्रादेशिकाः जनाः काभिः परिपूरिताः सन्ति? एतत् प्रादेशिकाः जनाः पर्वपरम्पराभिः परिपूरिताः सन्ति। एतत् प्रादेशिकाः जनाः काभिः समन्विताः सन्ति? एतत् प्रादेशिकाः जनाः बहुभाषाभिः समन्विताः सन्ति। बहुभाषाभिः समन्विताः पर्वपरम्पराभिः परिपूरिताः स्वलीलाकलाभिः च निष्णाताः एतत् प्रादेशिकाः जनाः कीदृशाः सन्ति? बहुभाषाभिः समन्विताः पर्वपरम्पराभिः परिपूरिताः स्वलीलाकलाभिः च निष्णाताः एतत् प्रादेशिकाः जनाः ऊर्जस्विनः सन्ति। बहुभाषाभिः समन्विताः पर्वपरम्पराभिः परिपूरिताः स्वलीलाकलाभिः च निष्णाताः एतत् प्रादेशिकाः जनाः केन ऊर्जस्विनः सन्ति? एतत् प्रादेशिकाः जनाः शरीरेण ऊर्जस्विनः, बहुभाषाभिः समन्विताः पर्वपरम्पराभिः परिपूरिताः स्वलीलाकलाभिः च निष्णाताः सन्ति। अधुना मालती वदति यत् महोदये, तत्र तु वंशवृक्षाः अपि प्राप्यन्ते। इदानीं शब्दार्थान् पश्यामः। मालती इत्यत्र मालती इति ईकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। मालती इति संज्ञापदम् अस्ति। महोदये अर्थात् अध्यापिके। तत्र इति स्थानबोधकम् अव्ययपदम् अस्ति। तस्मिन् स्थाने इत्यर्थः। तु इति अव्ययपदम् अस्ति। तो इति हिन्द्यर्थः। वंशवृक्षाः इत्यत्र वंशवृक्ष इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। बांस के पेड़ इति हिन्द्यर्थः। प्राप्यन्ते इत्यत्र प्र उपसर्गः आप धातुः आत्मनेपदं लट् लकारः प्रथमपुरुषः बहुवचनम् अस्ति। लभ्यन्ते इत्यर्थः। इदानीं भावं पश्यामः। प्राप्यन्ते अर्थात् लभ्यन्ते इति। के प्राप्यन्ते? वंशवृक्षाः प्राप्यन्ते। वंशवृक्षाः कुत्र प्राप्यन्ते? वंशवृक्षाः तत्र अर्थात् सप्तराज्येषु प्राप्यन्ते। तत्र तु वंशवृक्षाः अपि प्राप्यन्ते इति कां पृच्छति? तत्र तु वंशवृक्षाः अपि प्राप्यन्ते इति मालती शिक्षिकां पृच्छति। अध्यापिका वदति, आम्, प्रदेशेऽस्मिन् हस्तशिल्पानां बाहुल्यं वर्तते। आवस्त्राभूषणेभ्यः गृहनिर्माणपर्यन्तं प्रायः वंशवृक्षनिर्मितानां वस्तूनाम् उपयोगः क्रियते। इदानीं शब्दार्थान् पश्यामः। अध्यापिका अर्थात् शिक्षिका। आम् इति अव्ययपदम् अस्ति। हा इति हिन्द्यर्थः।
प्रदेशेऽस्मिन् प्रदेशे अस्मिन् इति विच्छेदः। सप्तराज्यसमूहे इति भावार्थः। प्रदेशे इत्यत्र प्रदेश इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। अस्मिन् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः पुल्लिङ्गं सप्तमी विभक्तिः एकवचनम् अस्ति। हस्तशिल्पानाम् इत्यत्र हस्तशिल्प इति अकारान्तनपुंसकलिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति। हस्तकलानाम् इत्यर्थः। बाहुल्यम् इत्यत्र बाहुल्य इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् आधिक्यम्। वर्तते इत्यत्र वृत् धातुः आत्मनेपदं लट् लकारः प्रथमपुरुषः एकवचनं च अस्ति। अस्ति इत्यर्थः। आवस्त्राभूषणेभ्यः इत्यत्र वस्त्र आभूषणेभ्यः इति विच्छेदः। आवस्त्राभूषण इति अकारान्तनपुंसकलिङ्गशब्दः पञ्चमी विभक्तिः बहुवचनम् अस्ति। अर्थात् वस्त्र आभूषणादिः सर्वम् अपि। गृहनिर्माणपर्यन्तम् इति अव्ययपदम् अस्ति। गृहनिर्माणं यावत् इत्यर्थः। प्रायः इति अव्ययपदम् अस्ति। बहुधा इत्यर्थः। वंशवृक्षनिर्मितानाम् इत्यत्र वंशवृक्षनिर्मित इति आकारान्तनपुंसकलिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति। वंशवृक्षैः निर्मितानाम् इत्यर्थः। वस्तूनाम् इत्यत्र वस्तु इति उकारान्तनपुंसकलिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति। पदार्थानाम् इत्यर्थः। उपयोगः इत्यत्र उपयोग इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। प्रयोगः इत्यर्थः। क्रियते इत्यत्र कृ धातुः आत्मनेपदं कर्मणि लट् लकारः प्रथमपुरुषः एकवचनं च अस्ति। विधीयते इत्यर्थः। अधुना वाक्यस्य भावार्थं पश्यामः। वर्तते अर्थात् अस्ति इति। किं वर्तते? बाहुल्यं वर्तते। केषां बाहुल्यं वर्तते? हस्तशिल्पानां बाहुल्यं वर्तते। कुत्र हस्तशिल्पानां बाहुल्यं वर्तते? अस्मिन् प्रदेशे हस्तशिल्पानां बाहुल्यं वर्तते। क्रियते अर्थात् विधीयते इति। किं क्रियते? उपयोगः क्रियते। केषाम् उपयोगः क्रियते? वस्तूनाम् उपयोगः क्रियते। कीदृशानां वस्तूनाम् उपयोगः क्रियते? वंशवृक्षनिर्मितानां वस्तूनाम् उपयोगः क्रियते। वंशवृक्षेभ्यः निर्मितानां केषां वस्तूनाम् उपयोगः क्रियते? आवस्त्राभूषणेभ्यः गृहनिर्माणपर्यन्तं वंशवृक्षेभ्यः निर्मितानां वस्तूनाम् उपयोगः क्रियते। अध्यापिका पुनः वदति। यतोहि अत्र वंशवृक्षाणां प्राचुर्यं विद्यते। साम्प्रतं वंशोद्योगोऽयम् अन्ताराष्ट्रियख्यातिम् अवाप्तोऽस्ति। इदानीं शब्दार्थान् पश्यामः। यतः इति अव्ययपदम् अस्ति। क्योंकि इति हिन्द्यर्थः। हि इति अव्ययपदम् अस्ति। अर्थात् निश्चयेन।
अत्र इति स्थानबोधकम् अव्ययपदम् अस्ति। सप्तराज्यसमूहे इति भावार्थः। वंशवृक्षाणाम् इत्यत्र वंशवृक्ष इति अकारान्तपुल्लिङ्गशब्दः षष्ठीविभक्तिः बहुवचनम् अस्ति। वंशपादपानाम् इत्यर्थः। प्राचुर्यम् इति अव्ययपदम् अस्ति। आधिक्यम् इत्यर्थः। विद्यते इत्यत्र विद् धातुः आत्मनेपदम् लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। वर्तते अथवा अस्ति इत्यर्थः। साम्प्रतम् इति अव्ययपदम् अस्ति। इदानीम् अथवा अधुना इत्यर्थः। वंशोद्योगः इत्यत्र वंश उद्योगः इति विच्छेदः। वंशोद्योग इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् वंशवृक्षैः वस्तूनां निर्माणकार्यम्। अन्ताराष्ट्रीयख्यातिम् इत्यत्र अन्ताराष्ट्रीयख्याति इति इकारान्तस्त्रीलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। अर्थात् संसारे प्रसिद्धिम् इत्यर्थः। अवाप्तोऽस्ति इत्यत्र अवाप्तः अस्ति इति विच्छेदः। अवाप्त इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। प्राप्तवान् इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन भावम् अवगच्छामः। विद्यते अर्थात् वर्तते। किं विद्यते? प्राचुर्यं विद्यते। केषां प्राचुर्यं विद्यते? वंशवृक्षाणां प्राचुर्यं विद्यते। कुत्र वंशवृक्षाणां प्राचुर्यं विद्यते? अत्र अर्थात् सप्तराज्येषु वंशवृक्षाणां प्राचुर्यं विद्यते। किमर्थं सप्तराज्येषु वंशवृक्षनिर्मितानां वस्तूनाम् उपयोगः क्रियते? यतोहि अत्र वंशवृक्षाणां प्राचुर्यं विद्यते, अतः वंशवृक्षनिर्मितानां वस्तूनाम् उपयोगः क्रियते। अवाप्तः अर्थात् प्राप्तवान्। कः अवाप्तः अस्ति? वंशोद्योगः अवाप्तः अस्ति। वंशोद्योगः काम् अवाप्तः अस्ति? वंशोद्योगः अन्ताराष्ट्रीयख्यातिम् अवाप्तः अस्ति। कदा अयं वंशोद्योगः अन्ताराष्ट्रीयख्यातिम् अवाप्तोऽस्ति? साम्प्रतम् अयं वंशोद्योगः अन्ताराष्ट्रीयख्यातिम् अवाप्तोऽस्ति। अयम् इति सर्वनामपदं कस्य कृते प्रयुक्तम्? अयम् इति सर्वनामपदं वंशोद्योगार्थं प्रयुक्तम्। ततः अभिनवः वदति यत् भगिनी प्रदेशोऽयं बह्वाकर्षकः ज्ञायते। इदानीं शब्दार्थान् पश्यामः। अभिनवः इत्यत्र अभिनव इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अभिनवः इति संज्ञापदम् अस्ति। भगिनी प्रदेशोऽयं, भगिनी प्रदेशः अयम् अर्थात् सप्तराज्यानां समूहः इति भावार्थः। बहवाकर्षकः इत्यत्र बहवाकर्षक इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अधिकरोचकः इत्यर्थः। ज्ञायते इत्यत्र ज्ञा धातुः कर्मणि लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। अर्थात् प्रतीयते इति भावः।
अधुना वाक्यस्य भावार्थं जानीमः। कः ज्ञायते? भगिनीप्रदेशः ज्ञायते। कः भगिनीप्रदेशः ज्ञायते? अयं भगिनीप्रदेशः ज्ञायते। अयं भगिनीप्रदेशः कीदृशः ज्ञायते? अयं भगिनीप्रदेशः बहवाकर्षकः ज्ञायते। ततः सलीमः पृच्छति यत् किं भ्रमणाय भगिनीप्रदेशोऽयं समीचीनः? शब्दार्थान् पश्यन्तु। सलीमः इत्यत्र सलीम इति अकारान्तपुल्लिङ्गशब्दः। प्रथमा विभक्तिः एकवचनं च अस्ति। सलीमः इति संज्ञापदम् अस्ति। किम् इति अव्ययपदम् अस्ति। क्या इति हिन्द्यर्थः। भ्रमणाय इत्यत्र भ्रमण इति अकारान्तनपुंसकलिङ्गशब्दः। चतुर्थी विभक्तिः एकवचनम् अस्ति। भ्रमणार्थम् इत्यर्थः। समीचीनः इत्यत्र समीचीन इति अकारान्तपुल्लिङ्गशब्दः। प्रथमा विभक्तिः एकवचनम् अस्ति। उत्तमः अथवा सम्यक् इत्यर्थः। अधुना वाक्यस्य भावार्थम् अवगच्छामः। कः समीचीनः अस्ति? अयं भगिनीप्रदेशः समीचीनः अस्ति। अयं भगिनीप्रदेशः किमर्थं समीचीनः अस्ति? अयं भगिनीप्रदेशः भ्रमणार्थं समीचीनः अस्ति। किं भ्रमणाय अयं भगिनीप्रदेशः समीचीनः अस्ति इति कः कं पृच्छति? किं भ्रमणाय अयं भगिनीप्रदेशः समीचीनः अस्ति इति सलीमः अध्यापिकां पृच्छति। तदा सर्वे छात्राः वदन्ति यत् महोदये, आगामिनि अवकाशे वयं तत्रैव गन्तुमिच्छामः। अधुना वाक्यस्य शब्दार्थान् पश्यामः। उच्चैः इति अव्ययपदम् अस्ति। उच्चस्वरेण इत्यर्थः। महोदये इत्यत्र महोदया आकारान्तस्त्रीलिङ्गशब्दः। सम्बोधने प्रथमा विभक्तिः एकवचनं च अस्ति। अर्थात् हे अध्यापिके। आगामिनि इत्यत्र आगामिन् नकारान्तपुल्लिङ्गशब्दः। सप्तमी विभक्तिः एकवचनम् अस्ति। अर्थात् अग्रिमे। अवकाशे इत्यत्र अवकाश इति अकारान्तपुल्लिङ्गशब्दः। सप्तमी विभक्तिः एकवचनम् अस्ति। विरामकाले इत्यर्थः। वयम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः। प्रथमा विभक्तिः बहुवचनं च अस्ति। अर्थात् छात्राः। तत्रैव इत्यत्र तत्र एव इति विच्छेदः। एते अव्ययपदे अर्थात् वहीं इति हिन्द्यर्थः। गन्तुम् इत्यत्र गम् धातुः तुमुन् प्रत्ययः अस्ति। एतत् अव्ययपदम् अस्ति। गमनाय अथवा गमनार्थम् इत्यर्थः। इच्छामः इत्यत्र इष् धातुः लट् लकारः उत्तमपुरुषः बहुवचनम् अस्ति। वाञ्छामः इत्यर्थः। अधुना वाक्यस्य भावम् अवगच्छामः। इच्छामः अर्थात् वाञ्छामः। आगामिनि अवकाशे वयं तत्रैव गन्तुम् इच्छामः। अस्मिन् वाक्ये वयम् इति पदं केभ्यः प्रयुक्तम्? आगामिनि अवकाशे वयं तत्रैव गन्तुम् इच्छामः। अस्मिन् वाक्ये वयम् इति पदं
छात्रेभ्यः प्रयुक्तम्। छात्राः किम् इच्छन्ति? छात्राः गन्तुम् इच्छन्ति। छात्राः कुत्र गन्तुम् इच्छन्ति? छात्राः तत्रैव गन्तुम् इच्छन्ति। वाक्ये तत्रैव इति पदेन कः अभिप्रायः वर्तते? वाक्ये तत्रैव इति पदेन भगिनीप्रदेशम् इति अभिप्रायः अस्ति। छात्राः कदा भगिनीप्रदेशं गन्तुम् इच्छन्ति? छात्राः अवकाशे भगिनीप्रदेशं गन्तुम् इच्छन्ति। कस्मिन् अवकाशे छात्राः तत्र एव गन्तुम् इच्छन्ति? आगामिनि अवकाशे छात्राः भगिनीप्रदेशं गन्तुम् इच्छन्ति। अधुना स्वरा वदति। भवत्यपि अस्माभिः सार्धं चलतु। अस्य शब्दार्थान् पश्यन्तु। भवत्यपि इत्यत्र भवती अपि इति विच्छेदः। भवती इति ईकारान्तस्त्रीलिङ्गसर्वनामशब्दः। प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् अध्यापिका। अपि इति अव्ययपदम् अस्ति। भी इति हिन्द्यर्थं बोधयति। अस्माभिः इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः। तृतीया विभक्तिः बहुवचनम् अस्ति। अर्थात् छात्रैः। सार्धम् इति अव्ययपदम् अस्ति। सह इत्यर्थः। साथ इति हिन्द्यर्थः। चलतु इत्यत्र चल् धातुः लोट् लकारः प्रथमपुरुषः एकवचनं च अस्ति। अर्थात् आगच्छतु। अधुना वाक्यस्य भावार्थं जानीमः। का चलतु? भवती चलतु। भवती कैः सार्धं चलतु? भवती अस्माभिः सार्धं चलतु। वाक्ये भवती इति पदं कस्य कृते प्रयुक्तम्? वाक्ये भवती इति पदम् अध्यापिकायाः कृते प्रयुक्तम्। अन्ते अध्यापिका वदति यत् रोचते मेऽयं विचारः। एतानि राज्यानि तु भ्रमणार्थं स्वर्गसदृशानि इति। अधुना वाक्यस्य शब्दार्थान् पश्यामः। रोचते इत्यत्र रुच् धातुः आत्मनेपदं लट्लकारः प्रथमपुरुषः एकवचनं च अस्ति। शोभते इत्यर्थः। मे इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः चतुर्थी विभक्तेः एकवचनस्य वैकल्पिकरूपम् अस्ति। मह्यम् इत्यर्थः। अर्थात् अध्यापिकायै। विचारः इत्यत्र विचार इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। चिन्तनम् इत्यर्थः। एतानि अर्थात् इमानि। राज्यानि अर्थात् सप्तप्रान्ताः इत्यर्थः। तु इति अव्ययपदम् अस्ति। तो इति हिन्द्यर्थः। भ्रमणार्थम् इति अव्ययपदम् अस्ति। भ्रमितुम् इत्यर्थः। स्वर्गसदृशानि इत्यत्र स्वर्गसदृश इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनं च अस्ति। अर्थात् स्वर्गसमानानि इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन भावम् अवगच्छामः। रोचते अर्थात् शोभते। कः रोचते? विचारः रोचते। कः विचारः रोचते? अयं विचारः रोचते।
अयं विचारः कस्मै रोचते? अयं विचारः मे रोचते। वाक्ये मे इति पदं कस्यै प्रयुक्तम्? वाक्ये मे इति पदम् अध्यापिकायै प्रयुक्तम्। सन्ति। कानि सन्ति? राज्यानि सन्ति। राज्यानि कीदृशानि सन्ति? राज्यानि स्वर्गसदृशानि सन्ति। कानि राज्यानि स्वर्गसदृशानि सन्ति? एतानि राज्यानि स्वर्गसदृशानि सन्ति। एतानि राज्यानि किमर्थं स्वर्गसदृशानि सन्ति? एतानि राज्यानि भ्रमणार्थं स्वर्गसदृशानि सन्ति। मित्राणि, एतावता अस्मिन् पाठे भारतस्य पूर्वोत्तरे विद्यमानानां 7 राज्यानां वर्णनम् अस्माभिः सविवरणं पठितम्। अग्रिमपाठे पुनः मिलामः। धन्यवादः।